नमस्कारः। अद्य वयं स्फोटवादं परिचिनुमः। स्फोट सिद्धान्तः भारतीय दर्शनेषु अत्यन्तम् आवर्जकः कश्चन। भर्तृहरिणा वाक्यपदीये अयं सिद्धान्तः प्रवर्तितः इति प्रायः सर्वे वदन्ति, परन्तु ततः प्राक् महाभाष्ये स्फोटः उक्तः वर्तते। एवं तर्हि स्फोटः शब्दः ध्वनिः शब्दगुणः कथं भेर्याघातवत् तद्यथा भेर्याघातः भेरीम् आहत्य कश्चित् 20 पदानि गच्छति, कश्चित् 30, कश्चित् 40, स्फोटश्च तावानेव भवति इति। एवमेव प्रत्याहार आह्निके चतुर्थ सूत्रे अथवा उभयतः स्फोटमात्रं निर्दिश्यते इत्युक्तम्। अयं स्फोटवादः स्फोटायनः इति ऋषिणा आरब्धः इति आचार्यः नागेशः मन्यते। वैयाकरण नागेशः स्फोटायन ऋषेर्मतं परिष्कृत्य उक्तवान् तेन प्रीयतां परमेश्वरः इति तेन उक्तमस्ति स्फोटवादान्ते। तत्र स्फोटवादस्य परिचयात् प्राक् प्राचीनाः वैयाकरणाः वाग्विषये किं वदन्ति इति एकवारं पश्यामः। ओंकार एव वाक् इति, ओंकार एव सर्वा वाक् इति श्रुतिः वदति। भर्तृहरिः वदति अनादि निधनं ब्रह्म शब्द तत्वं यद् अक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति। अनादि निधनं नाम न विद्यते आदिः निधनञ्च यस्य। ब्रह्म शब्द ब्रह्म उच्यते। शब्द ब्रह्म अर्थरूपेण विवर्तते इति एतेषां मतम्। इयं वाक् परावाक् इत्युच्यते। अनन्तरं पश्यन्ति मध्यमा वैखरी इति वाक्त्रयं वर्तते। परावाक् ब्रह्म भवति, वैखरी वाक् अस्माभिः श्रूयमाणा वाक्। विकारः नाम देहेन्द्रिय संघातः। तत्र जायमाना वाक् वैखरी। मध्यमा
इति वाक् हृदयदेशे वर्तते। पश्यन्ति इति वाक् लोकव्यवहारम् अतीता वर्तते। परन्तु योगिनः तस्यामपि वाचि पश्यन्त्यामपि वाचि प्रकृतिप्रत्यय विभागम् अवगच्छन्ति। सा पश्यन्ति वाक् स्वयं प्रकाश इत्यपि उच्यते। मध्यमा वाक् हृदयदेशस्था अस्माकं व्यवहारस्य कारणं भवति। तत्र स्फोटः सामान्यतः व्यक्तिस्फोटः, जातिस्फोटः इति द्विविधः। व्यक्तिस्फोटः सखण्डस्फोटः, अखण्डस्फोटः इति द्विधा भवति। सखण्डस्फोटः सखण्डवर्णस्फोटः, सखण्डपदस्फोटः, सखण्डवाक्यस्फोटः इति त्रिधा भवति। अखण्डस्फोटस्तु अखण्डपदस्फोटः, अखण्डवाक्यस्फोटः इति वर्तते। अष्टौ स्फोटाः भवन्ति। सखण्डवर्णस्फोटः, सखण्डपदस्फोटः, सखण्डवाक्यस्फोटः, अखण्डपदस्फोटः, अखण्डवाक्यस्फोटः, वर्णजातिस्फोटः, पदजातिस्फोटः, वाक्यजातिस्फोटः इति। इदं सर्वम् अस्माभिः न विवरणीयम्। अखण्डवाक्यस्फोटे एव आचार्याणां तात्पर्यं शब्दकौस्तुभे उक्तं। यद्यपि इह अष्टौ पक्षाः उक्ताः तथापि वाक्यस्फोटपक्षे तात्पर्यं ग्रन्थकृताम्। तत्रापि जातिस्फोट इति अवधेयं, नाम वाक्यजातिस्फोटे तात्पर्यम् इति वर्तते। स्फोटो नाम कः? स्फुटति अर्थः अस्मात् इति व्युत्पत्त्या स्फोटः सिद्ध्यति। कैयटः आह वैयाकरणाः वर्णातिरिक्तस्य पदस्य वाक्यस्य वा वाचकत्वम् इच्छन्ति इति। अत्र एवं ग्रन्थेषु बहुधा स्फोटः उक्तः वर्तते। वयं तु स्फोटस्वरूपं तद्विषये इतरेषाम् अभिप्रायं च पश्यामः। यतः ग्रन्थसन्दर्भाः उच्यन्ते चेत् अस्माकं स्पष्टता न भवति। तत्र वाक्येन विवरणं कुर्मः। वाक्यं तावत् निरवयवं, तस्य अवयवः नास्ति। परन्तु अविद्यावशेन वाक्ये अवयवाः सन्ति इति अस्माभिः ज्ञायते। अवयवाः के भवेयुः?
वर्णाः पदानि वा, परन्तु एते अवयवाः वाक्ये कथं ज्ञायन्ते, अविद्यावशेन ज्ञायन्ते इति भर्तृहरिमतम्। तन्मतं पश्यामः। प्रथमतः शब्दं कश्चन उच्चारयति, अन्यः अर्थम् अवगच्छति। इयम् अर्थावगतिः केनचित् कारणेन किल भवति। कारणं विना शब्दात् अर्थावगतिः न भवति। किं तत् कारणम् इति चेत् स्फोटः एव कारणम् इति स्वीकुर्मः। कथम् इति चेत् पश्यन्तु, कार्यात् कारणानुमानम्, अर्थावगतिः शब्दम् अनुमिनोति, अनुमापयति। तत्र प्रश्नः, शब्दस्य अनुमानं किमर्थं, शब्दस्तु श्रूयते किल इति। तत्र वदति, श्रूयमाणः वर्णसमूहः शब्दो न, वर्णातिरिक्तः शब्दः कश्चन वर्तते, तस्य शब्दस्य स्फोटः इति नाम। जनाः एवं वदन्ति, शब्दात् अर्थं प्रतिपद्यामहे इति। वर्णसमूहः यदि शब्द स्यात्, वर्णसमूहो नाम बहवो वर्णाः, एकैकस्य वर्णस्य उच्चारणानन्तरं द्वितीयवर्ण उच्चारणकाले प्रथमवर्णज्ञानं गतं, तत् संस्कारः वर्तते। तर्हि शब्दात् अर्थं प्रतिपद्यामहे इति कथं वक्तुं शक्यते। वर्णसंस्कारात् अर्थं प्रतिपद्यामहे इति किल वक्तव्यं। संस्कारः न शब्दः। तर्हि एवं वक्तव्यं, रामः इत्युक्तौ रेफ उत्तर आकारोत्तर मकारोत्तर अकारोत्तर विसर्जनीयाः भवन्ति। पूर्व वर्ण जनित संस्कार युक्तः अंतिम वर्णः एव शब्दः इति चेत्, तर्हि प्रश्नः, न हि शब्द शब्देन संस्कार विशिष्ट अंतिम वर्णः वक्तुं शक्यते। अपि च वर्णानां वाचकत्वं, पदं नाम वर्णसमुदायः, वर्णसमुदायस्य वाचकत्वे शब्दात् अर्थं प्रतिपद्यामहे इति शब्दात् इति एकवचनं न युक्तं स्यात्। अपि च स्फोटः शब्दः इति वक्तुं न शक्यते। श्रोत्रग्राह्यः किल शब्दः, श्रोत्रेन्द्रियेण गृह्यमाणः किल शब्दः, कथं स्फोटः शब्दः भवितुमर्हति इति प्रश्नः। तत्र उच्यते, श्रोत्रग्राह्यः यदि शब्दः स्यात् तर्हि तत्र निर्झर शब्दः भवति। तस्य शब्दस्य श्रोत्रग्राह्यत्वमस्ति।
अर्थबोधकत्वमस्ति वा? अतः शब्दो नाम श्रोत्रग्राह्यः इति न। तर्हि धूमेन वह्नेः अनुमानं क्रियते किल? धूमेन वह्नेः अर्थस्य प्रतीतिः भवति इति कृत्वा धूमः शब्दः भवतु इति प्रश्नः। तत्र वैयाकरणाः वदन्ति धूमः शब्दः न भवितुमर्हति। कुतः इति चेत् गौः इति श्रोत्रेण श्रूयते चेत् बहवः अर्थाः प्रतिभासन्ते। गौः नाम सूर्यरश्मिः, गौः नाम प्राणिविशेषः, गौः नाम वाक्, बहवः अर्थाः तत्र प्रतीयन्ते। तत्र प्रश्नः भवति येषाम् अर्थानां शब्दः कः इति प्रश्नः भवति। किं समाधानं भवति? यतः अर्थप्रतिपत्तिर्भवति सः शब्दः इति समाधानं भवति। एवं धूमविषये भवति वा? धूमविषये धूमात् अग्नेः अनुमानं भवति चेदपि एतादृश प्रक्रिया भवति वा? न भवति। यतः तेषाम् अर्थप्रतिपत्तिः सः शब्दः कदा श्रोत्रेण प्रतिभासः यदा भवति तदानीं निश्चीयमानः शब्दः भवति। धूमस्तु तादृशः नास्ति। परन्तु लोके जनाः वर्णसमूहमेव शब्दं मन्यन्ते किल इति चेत् तत्र उच्यते वर्णाभिव्यक्तः स्फोटः अर्थप्रतीतिं जनयति। जनाः किं चिन्तयन्ति? वर्णैरेव अर्थप्रतीतिर्भवति इति चिन्तयन्ति। अयं भ्रमः इति। तत्र वैयाकरणानां पक्षे मतद्वयं वर्तते। वर्णाः श्रूयमाणाः स्फोटस्य अभिव्यञ्जकाः। स्फोटः शब्दः स एव अर्थप्रत्यायकः। वर्णैः अभिव्यज्यमानः स्फोटः इति तेषां पक्षः एकः। द्वितीयः पक्षः ध्वनिभिः स्फोटस्य अभिव्यञ्जनम् इति। तत्र कश्चन प्रश्नः इतरैः दार्शनिकैः क्रियते। कः प्रश्नः? गौः इति वर्णसमुदायः वर्तते। तत्र गौरित्यत्र गकार औकार विसर्जनीयाः सन्ति। अथ गौरित्यत्र कः शब्दः? गकार औकार विसर्जनीयाः इति भगवान् उपवर्षः इति शाबरभाष्ये उक्तम्। आचार्याः शंकराचार्याः अपि इदम् उदाहरन्ति देवताधिकरणे। तत्र पश्यन्तु
कश्चन प्रश्नः गकारः अभिव्यञ्जकः औकारः अभिव्यञ्जकः चेत् तर्हि गकारः अभिव्यञ्जकः किल तदानीमेव स्फोटः अभिव्यक्तः भवति चेत् तर्हि द्वितीयादि वर्णाः व्यर्थाः इति प्रश्नः तत्र वदन्ति वैयाकरणाः प्रथमवर्णेनैव अभिव्यक्तिः जायते द्वितीयादिवर्णाः तत्र अतिशयम् आदधति कथं पश्यतु रत्नपरीक्षकाः भवन्ति किल ते रत्नं परीक्षन्ते प्रथमवारं पश्यन्ति इदं रत्नम् इदं हीरा इति वदन्ति मन्यता हीरा इति भाषायाम् उच्यते इति वदन्ति न त्यजन्ति पुनः पुनः पश्यन्ति तत्र तर्हि निरवध्यं रत्नतत्त्वं चकास्ति एवमेव अत्रापि प्रथमवर्णश्रवणेन स्फोटः अभिव्यक्तो जातः चेदपि स्फुटतरप्रतिपत्त्यर्थं वर्णान्तराणि प्रयुज्यन्ते इति अत्र कैयटाचार्यः वदति स्फोटस्य ध्वनयः व्यञ्जकः ध्वनयः एव स्फोटस्य व्यञ्जकाः वर्णस्यापि ध्वनयः एव व्यञ्जकाः इति ध्वनयः वायवः वायुविशेषाः ध्वनयः ते एवं वदन्ति एते ध्वनयः वायुविशेषाः चञ्चलाः उच्चारण समनन्तरं ते नश्यन्ति तत्र वर्णाभिव्यञ्जनं कुर्वन्ति वर्णाः भिन्न भिन्न रूपाः वर्तन्ते ते अपरमार्थाः यथा अस्माकं मुखं दर्पणे मणौ कृपाणे च दृश्यमानं भिन्न भिन्न आकारं दृश्यते तद्वत् एते वर्णाः अपारमार्थिकाः कृपाणादिषु दृश्यमानं दीर्घत्वादिकं यथा अपरमार्थः तद्वत् अत्र अस्माभिः स्फोटः कार्येण अनुमितः इत्युक्तम् वस्तुतः स्फोटः कार्येण नानुमीयते स्फोटः प्रत्यक्षः इति वदन्ति वैयाकरणाः तत्र यथा वा अद्वैतिनः ब्रह्म अस्ति अस्ति इति सर्वेषु प्रत्ययेषु अनुस्यूततया भाति इति वदन्ति प्राचीनाः तद्वत् एतेपि स्फोटः सर्वेषु प्रत्यक्षेषु विषयः इति वदन्ति एवञ्च पदम् इति बुद्धेः
पदस्फोटः विषयः। वाक्यम् इति बुद्धेः वाक्यस्फोटः विषयः। पदस्फोटात् पदार्थप्रतिपत्तिः, वाक्यस्फोटात् वाक्यार्थस्य प्रतिपत्तिः इति तेषां मतम्। अन्यदपि अत्र तेषां मते द्रष्टव्यं। नैयायिकादयः पदे व्युत्पत्तिं स्वीकुर्वन्ति। मया प्रथमदिने उक्तं व्युत्पत्तिर्नाम पदपदार्थसम्बन्धग्रहः, शक्तिग्रहः इति वा भवतु। ते वदन्ति लोके जनाः कथं व्युत्पद्यन्ते? गौः, रामः, घटः इत्युक्तौ व्युत्पत्तिर्भवति वा? श्रोतुः गौः तत्र अस्ति, गाम् आनय, घटं पश्य इत्यादि प्रयोगाः क्रियन्ते चेदेव व्युत्पत्तिर्भवति। एवञ्च ते वदन्ति वाक्यस्यैव व्युत्पत्तिः, वाक्यमेव बोधकं, पदानां तत्र व्युत्पादकत्वं नास्ति, पदानां बोधकत्वं नास्ति। तर्हि वाक्ये पदानि दृश्यन्ते किल इति चेत् दृश्यन्ते एव, केवलं प्रतिभासः सः। वस्तुतः वाक्यं निरवयवम् इति तेषाम् आशयः। तर्हि वाक्यार्थः पदार्थेभ्यः भिन्नः इति भवतां मतम्। पदार्थस्य सत्यत्वम् अस्ति वा न वा? पदार्थः असत्यः। असत्यस्य पदार्थस्य कल्पनं किमर्थं क्रियते भवता? वाक्यार्थ अवगमार्थं क्रियते। असत्ये वर्त्मनि स्थित्वा ततः सत्यं समीहते इति वदन्ति किल। लोके पश्यन्तु, असत्यस्यापि सत्यं प्रति उपायत्वं वर्तते। सर्पदंशः वस्तुतः न जातः। अयं चिन्तयति सर्पः दष्टवान् इति, तत्र सत्यं मरणं जायते। लिप्यक्षराणि वस्तुतः वर्णाः न भवन्ति, वर्णाः न भवन्ति। यदि वर्णाः भवन्ति तर्हि एक एव गकारः भिन्न भिन्न लिपिषु कथं लिख्यते? एवञ्च असत्येन लिप्यक्षरेण यथा वा सत्यस्य अर्थस्य प्रतिपत्तिर्भवति, यथा वा असत्यस्य सर्पदंशस्य सत्यं मरणं प्रति हेतुत्वं, तथा असत्यस्य पदार्थस्यापि वाक्यार्थ अवगतिं प्रति हेतुत्वम् अस्ति इति तेषाम् आशयः। एवं प्रकृतिप्रत्यय विभागोऽपि असत्यः इति वदन्ति। उदाहरणं वदामि। इदं तु महाभाष्यकारेण उक्तमस्ति। काले नदन्ति नागाः इति प्रयोगः। काले नदन्ति नागाः इति प्रयोगः। कालेन कृष्णेन दन्तिना हस्तिना अगाः त्वं गतवान् इति एकः अर्थः। अथवा काले समये नदन्ति शब्दं कुर्वन्ति नागाः, नागाः नाम हस्तिनः इति वा भवतु, सर्पाः इति वा भवतु, अर्थद्वयं भवति। एवञ्च इयं प्रकृतिः अयं प्रत्ययः इति कल्पना मात्रम्। अतः पदानां स्वरूपमेव नियतं नास्ति।
एवमेव पदस्वरूपम् इति वक्तुं न शक्यते। श्वेतः धावति इति उच्यते। श्वा इतः धावति, श्वेतः धावति इत्यपि वक्तुं शक्यते। एवञ्च पद अवधारणमेव दुःशकं वर्तते। अपि च दध्यत्र इत्यत्र इकारः न दृश्यते, दध्नः प्रतीतिर्भवति इति। एवं तत्र तेषां मतम् उपपादितं वर्तते। इमं स्फोटवादम् अन्ये दार्शनिकाः न स्वीकुर्वन्ति। ते हि एवं वदन्ति, अनुमानेन स्फोटः स्वीक्रियते वा, प्रत्यक्षेण स्वीक्रियते वा? अनुमानं तु न भवति। कुतः? प्रात्यक्षिकाः ये वर्णाः तेषां समूहेनैव अर्थप्रतीतिः जायते। किमर्थं स्फोटस्य अनुमानं कर्तव्यम् इति। वर्णैः स्फोटः अभिव्यज्यते इति भवता उच्यते। तत्र रत्नदृष्टान्तोऽपि भवता उक्तः। रत्नं तु सावयवं, पुनः पुनः दर्शनेन अधिकप्रतीतिः भवितुमर्हति, विशदप्रतीतिः भवितुमर्हति। वयम् एकं बालकं पश्यामः, प्रीत्या दूरात् पश्यामः, आनन्देन पश्यामः। समीपे गत्वा तं बालकं शिशुं हस्ते स्वीकृत्य एकैकम् अवयवं सम्यक् पश्यामः। भगवन्तं तथा पश्यामः, भगवतः मूर्तिं तथा पश्यामः। यत्र अवयवाः सन्ति तत्र तथा भवितुमर्हति। भवतां मते स्फोटः निरवयवः, तस्य अवयवः एव नास्ति इति स्वीकृतं। तत्र पुनः पुनः अभिव्यञ्जनेन किं प्रयोजनम् इति वदति। तत्र ध्वनिव्यङ्ग्यत्वपक्षोऽपि अयुक्तः। कथं? ध्वनिव्यङ्ग्यत्वं स्फोटस्य स्वीक्रियते चेत् किमर्थं वर्णानां सत्वं, वर्णानाम् अभिव्यक्तिः किमर्थं स्वीक्रियते? अपि च भवता उक्तं तत्र असत्यात् सत्यप्रतीतिः इति। असत्यात् सत्यप्रतीतिः कुत्रापि न भवति। पश्यन्तु, सर्प विष शङ्कया मरणं जातम् इति उच्यते। शङ्का तु सत्यैव किल। सर्प दंशनम् असत्यं स्यात्, दंशन शङ्का, दंशन शङ्का तु सत्या किल। अतः असत्यात् सत्य प्रतिपत्तिः नास्त्येव। लिप्यक्षरस्थलेपि लिप्यक्षरैः वर्णानां प्रतीतिर्जायते। वर्णानां प्रतीतिः सत्या, लिप्यक्षराणि सत्यानि किल इति। तत्र शब्दात् अर्थं प्रतिपद्यामहे इति अनुभवबलात् वर्णातिरिक्त शब्दः कश्चन अस्ति इति उक्तम्। तत्र शबरस्वामी आचार्यः वदति, मीमांसा भाष्यकारः, पूर्वपूर्व वर्णजनित संस्कार सहितः अन्त्यः वर्णः वाचकः इति।
एवञ्च शब्दात् इति एकवचनमपि संगच्छते इति। अत्र कश्चन प्रश्नः भवति। एकं पदमस्ति, बहवो वर्णाः भवन्ति, तेषां वर्णानां बहुत्वे सति एकं पदम् इति प्रयोगः कथम्? एकं पदम् इति प्रयोगः कथम् इति चेत् एक अर्थं निमित्तीकृत्य एकम् अर्थं बोधयति इति कृत्वा एतेषां वर्णानां विषये एकत्वप्रत्ययः इति। तत्र पृच्छते एकार्थप्रतीतिः भवति चेत् पदम् इति बुद्धिः भवति, पदम् इति बुद्धिर्भवति चेत् अर्थप्रतीतिर्भवति। एवञ्च अन्योन्याश्रयः, अर्थप्रतीतिर्जायते चेत् पदबुद्धिः, पदबुद्धौ सत्याम् एकस्य अर्थस्य प्रतीतिः इति अन्योन्याश्रयः भवति इति प्रश्नः कृतः। तत्र वदन्ति मीमांसकाः तथा नास्ति, अन्योन्याश्रयः नास्ति। तत्र केचन वर्णाः स्मर्यमाणाः, स्मर्यन्ते, अंतिम वर्णः अनुभूयते, तत्समूहेन अर्थप्रतीतिः जायते। एकं पदम् इति ज्ञानेनैव अर्थप्रतीतिः न जायते, वर्णसमूहेन अर्थप्रतीतिर्जायते। अर्थप्रतीतौ जातायां कश्चन पृच्छति एकं पदमिति व्यवहारः कथम् इति पृष्टे वयम् एकप्रतीति एकार्थप्रतीति जनकत्वात् एकं पदमिति ब्रूमः एतान् वर्णान् इति। अतः अन्योन्याश्रयः नास्त्येव इति। तत्र इदं पृष्टं तैः, काले नदन्ति नागाः इत्यत्र पदविभाग ज्ञानम् अशक्यं भवति, एवं प्रकृतिप्रत्यय विभाग ज्ञानमपि नास्ति इति। तत्र मीमांसकैः लोकवेदाधिकरणे पदावधारणोपाय सूत्रय इति श्लोकेन अस्य समाधानम् उक्तम्। किं समाधानम् उक्तम् इति चेत् कुत्रचित् पदभेदः स्वरेण भवति, कुत्रचित् तत्र क्रमेण भवति। पश्यन्तु, रसः सरः इत्यनयोः पदयोः कथं भेदः? वर्णक्रम विपर्यासात् भवति। कुत्रचित् स्वरेण पदभेदः भवति इत्यादिकं तत्र विस्तरेण उक्तमस्ति। एवञ्च स्फोटः अतिरिक्तः न स्वीकार्यः इति वदन्ति। स्फोट विषये तत्र वाचस्पतिमिश्राः भामत्यां शाङ्करसूत्रभाष्य व्याख्याने विस्तरेण वदन्ति, तत्त्वबिन्दौ अपि बहु निरूपयन्ति आचार्याः।
अत्र शबरस्वामिनः मीमांसा भाष्यकाराः अस्माभिः पूर्वोक्तरीत्या वर्णसमूहः पदम् इति साधयन्ति। अथ गौरित्यत्र कः शब्दः गकार औकार विसर्जनीयाः इति भगवान् उपवर्षः इति आरभ्य शबरस्वामिनः विवृण्वन्ति। श्लोकवार्तिके कश्चन विशेषः वर्तते। विस्तृतरूपेण स्फोटवादं निरूप्य ते आचार्याः अन्ते वदन्ति पूर्व वर्ण संस्कार सहितः अन्त्यो वर्णः वाचकः इति भाष्यकाराः वदन्ति। तत्र अन्त्यवर्णः साक्षात् अर्थबोधकः, इतर वर्णाः संस्कारद्वारा अर्थबोधकाः इति उक्त्वा शब्दात् इति एकवचनम् अन्त्यवर्णपरतया वक्तुं शक्यते। अन्त्यवर्णस्तु एकः किल इति रीत्या ते लिखन्ति आचार्याः भट्टपादाः, कुमारिलभट्टपादाः। वर्णोऽन्त्यः गमकस्तस्य शब्दत्वात् मुख्यता भवेत् इति श्लोकवार्तिकम्। अत्र स्फोटवादे अन्तिम श्लोकः कश्चन वर्तते। तत्र अस्माभिः चिन्ता कर्तव्या। स किमर्थम् अस्माभिः वर्णातिरिक्तस्फोटस्य खण्डनं कर्तव्यम् इति पृष्टवान्। वर्णातिरिक्तः प्रतिषिध्यमानः पदेषु मन्दं फलम् आदधाति। किमर्थं वर्णातिरिक्तस्फोटः प्रतिषिध्यते? किं फलं? मन्दं फलमस्ति। वर्णातिरिक्तः स्फोटः भवतु, तेन किं भवताम् इति प्रश्नः। समादधाति कार्याणि वाक्यावयवाश्रयाणि सत्यानि कर्तुं कृत एष यत्नः। वाक्य अवयवेषु बहूनि कार्याणि सन्ति। तानि कार्याणि सत्यानि भवन्ति कदा? वाक्यं सावयवं भवति चेदेव। वाक्यं निरवयवं, वाक्यं नाम स्फोटः इत्युक्तौ वाक्य अवयवेषु क्रियमाणानि कार्याणि असत्यानि भवेयुः। किं कार्यं क्रियते इति चेत् पश्यन्तु, अग्नये जुष्टं निर्वपामि इति मन्त्रः। अग्नये जुष्टं निर्वपामि इति मन्त्रः प्रयुज्यते। कुत्र? इष्टौ प्रयुज्यते। दर्शपूर्णमासेष्टौ प्रयुज्यते, अग्नेये प्रयुज्यते। विकृतियागः, सौर्ययागः। तत्र अग्नये जुष्टं निर्वपामि इति वक्तुं न शक्यते। तत्र सूर्यो देवता। सूर्याय जुष्टं निर्वपामि इति उच्यते। अग्नये जुष्टं निर्वपामि इति एकं वाक्यं। तत्र अवयवाः मिथ्याभूताश्चेत् तत्र अग्नये इति स्थाने सूर्याय इति पठनमस्ति किल, तत् मिथ्याभूतं स्यात्। एवं बहूनि वाक्यावयवकार्याणि सत्यानि कर्तुम् अयं प्रयत्नः इति आचार्यः भट्टपादः आह। प्राभाकरमीमांसकाः अपि स्फोटं न स्वीकुर्वन्ति। ते च भाष्यकार रीतिम् अनुसृत्य अन्तिमो वर्णः वाचकः इति लिखन्ति।
शांकर भाष्ये आचार्याः वर्णा एव तु शब्दः इति भगवान् उपवर्षः इति आरभ्य स्फोटस्य निरासं कृतवन्तः। वर्णाः अनेके किल, तर्हि एकं पदम् एकः शब्दः इति व्यवहारः कथम् इति प्रश्नमपि आचार्याः कृतवन्तः। संभवति अनेकस्यापि एकबुद्धिविषयत्वम् एकबुद्धिविषयत्वात् एकत्वम्, एका या बुद्धिः तद्विषयत्वात् एकत्वम् इति आहुः। वदन्ति पंक्तिः वनं सेना शतं सहस्रम् इत्यादि दर्शनात् सूत्रभाष्य वचनमिदम्। या तु गौरिति एकोऽयं शब्दः इति बुद्धिः सा बहुष्वेव वर्णेषु एकार्थ अवच्छेद निबन्धना। एक अर्थ अवच्छेदो नाम एकस्य अर्थस्य प्रतिपादकत्वात् एक शब्दः इति बुद्धिर्भवति, व्यवहारः भवति। औपचारिकी वनसेनेति बुद्धिवत् इत्युक्तम् आचार्यैः। वनम् इति एकवचनान्तेन प्रयोगः क्रियते। बहवः वृक्षाः भवन्ति किल तत्र। तत्र अन्यः प्रश्नः आचार्यैः समाहितः, यदि वर्णाः एव शब्दः एकबुद्धिविषयताम् आपद्यमानाः, वर्णाः एव यदि पदं, तर्हि राजा जारा कपिः पिकः इत्यादिषु पदवैलक्षण्यं कथं विलक्षणतया हि तत्र पदप्रतीतिर्भवति इति प्रश्नः। तत्र एवं भाषितम् आचार्यैः, सत्यं समस्तवर्णेषु पदप्रत्ययः भवति। ते ये वर्णाः अन्यत्रापि भवेयुर्नाम तेषां वर्णानाम् अत्र प्रत्यवमर्शः भवतु नाम, तथापि क्रमविशेषोऽपि अपेक्षितः। यथा क्रमविशेषविशिष्टाः पिपीलिकाः पंक्तिपदेन उच्यन्ते, एवञ्च क्रमविशेषविशिष्टानां वर्णानामेव पदविशेष व्यवहारः इति। एवञ्च राजा इत्यत्र या आनुपूर्वी वर्तते सा आनुपूर्वी जारा इत्यत्र नास्ति, अतः वैलक्षण्य बुद्धि भवितुम् अर्हति। विशिष्टाद्वैत सिद्धान्ते श्रीभाष्यम् इति ब्रह्मसूत्र भाष्यं प्रसिद्धं। तत्र आचार्याः श्रीमद् रामानुजाचार्याः शब्दस्य एकरूपत्वमपि न साधीयः, गकारादेः बोधकस्यैव श्रोत्रग्राह्यत्वेन शब्दत्वादिति तत्र वर्णानामेव शब्दत्वम् अब्रुवन्। तत्र व्याख्यातारः सुदर्शन भट्टपादाः श्रुतप्रकाशिकायां विस्तरेण स्फोटवादं निरूप्य खण्डयन्ति। तत्र सारः एवं वर्तते, वर्णैः स्फोटः अभिव्यज्यते चेत् द्वितीय वर्णः व्यर्थः स्यात्। अपि च
गवयः इत्यत्रापि गकारः वर्तते, गौरित्यत्रापि गकारः वर्तते। यदि प्रथमवर्णः एव अभिव्यञ्जकः तर्हि गौः इत्युक्ते गवयस्यापि बोधः स्यात्। वर्णसमुदायो व्यञ्जकः इति पक्षे प्रश्नः क्रमेण उच्चारितानां शब्द वर्णानां समुदाय भावः कथं भवति? युगपत् स्थितौ एव समुदाय व्यवहारः पूर्व वर्ण जनित संस्कारः सहायकः तत् युक्तः अंतिम वर्णः व्यञ्जकः इति चेत् तर्हि तस्यैव वाचकत्वं स्वीक्रियताम्। किमर्थम्? अननुभूतस्य अप्रसिद्धस्य स्फोटस्य मध्ये स्वीकारः। इयमेव युक्तिः तार्किकैरपि कथिता वर्तते। वर्णाः बहवः, तथापि शब्दः इति प्रतीतिः श्रोत्रग्राह्यत्व निबन्धना इति ते तत्र उपादयन्ति। एवञ्च श्रूयमाण वर्णातिरिक्तः स्फोटः न स्वीकर्तव्यः इति श्रुतप्रकाशिकायाम् अपि उक्तं वर्तते। अयं स्फोटः एकः इति स्वीक्रियते वैयाकरणैः। अयञ्च स्फोटः नित्यः इति च स्वीक्रियते। यतः एकस्मिन् स्फोटे एकस्मिन् विभौ, विभुर्नाम सर्वव्यापकः, एकस्मिन् व्यापके नित्ये स्फोटे कत्वं खत्वं इत्यादयः विरुद्धाः धर्माः न भवन्ति। परन्तु क ख इत्यादि प्रतीतिः कथं जायते इति चेत् तैरुच्यते भाष्ये उक्तमस्ति व्यञ्जकैः वर्णैः ध्वनिभिर्वा व्यञ्जकैः वर्णैः तत्र ककारः खकारः इति इत्यादि प्रतीतिः भवति। क्षम्यतां, व्यञ्जकैः वर्णैः ध्वनिभिर्वा एवं प्रतीतिः भवति इति ते वदन्ति। भाष्ये उक्तं श्रोत्रोपलब्धिः बुद्धिनिर्ग्राह्यः प्रयोगेण अभिज्वलितः आकाशदेश शब्दः इति। श्रोत्रोपलब्धिः नाम तत्र क ख इति रूपेण अभिव्यक्तिः श्रोत्रोपलब्धिः इति उच्यते। बुद्धिनिर्ग्राह्यः इत्यस्य पदादिरूपेण बुद्ध्या भासते इत्यर्थः। अनन्तरं
प्रयोगेण अभिज्वलितः वैखरी इति तु वैखरी रूपेण अभिव्यक्तत्वं प्रयोगेण अभिज्वलितत्वम् इति तत्र स्फोटस्य विभुत्वं नित्यत्वं च यदुक्तम् अन्यदपि स्फोट विषये उक्तम् अयं स्फोटः परा पश्यन्ति मध्यमा वैखरी इत्यत्र परावाक् न स्फोटः पश्यन्ति वाक् एव स्फोट शब्देन उच्यते इत्यपि वदन्ति। एवं लिखन्ति मध्यमा वाक् या भवति तस्याः नादरूपांशः आन्तरः स्फोटः इत्यपि पक्षः तैः उच्यते। तत्र सूक्ष्मा वाक् मध्यमा भवति तस्याः एव अंशः नादरूपांशः आन्तरः स्फोटः इति कथ्यते इत्यपि तत्र उक्तं। स्फोट विषये मतभेदाः भवन्ति परन्तु अन्ये दार्शनिकाः स्फोटं न स्वीकुर्वन्ति तथापि अयं स्फोट सिद्धान्तः बहुभिः इतरैः दार्शनिकैः यद्यपि खण्डितः तथापि अत्यन्तं प्राचीनः भाष्यकारेण अनुमतः हेलाराजीयादिषु अत्यन्तं विस्तरेण साधितः अस्माकं दार्शनिकानां परमं भोग्यं स्थानं कल्पयति इत्यत्र विवादः नास्ति इत्युक्त्वा अद्य अहं विरमामि। प्रश्नाः सन्ति चेत् अनम्यूट् कृत्वा प्रष्टुं शक्यते। आचार्याः नमस्कारः। नमस्कारः। अडिग मधुसूदन अडिग। तत्र स्फोटवादे मौनिश्लोकादौ ते कथं बोधम् उपवर्णयन्ति व्यञ्जकध्वनेः तत्र अभावात्। वर्णः तत्र वर्णपक्षोऽपि अस्ति किल वर्णैः वर्णाः अपि तत्र भवन्ति। वर्णः मौनिश्लोकस्थले श्रूयमाणवर्णाः अपि न सन्ति ध्वनिरपि नास्ति तत्र अनुमानमेव भवति। तत्र स्फोटः वक्तव्यः इति नास्ति अनुमानमेव। अनुमानेन ते अर्थं बुद्धं अनुमानेन नैयायिकाः अपि एवं अनुमानेन स्वीकुर्वन्ति। अनुमानेन पदज्ञानं प्राप्य ततः बोधः भवति इति ततः स्फोटः निमीयताम् ततः स्फोटः निमीयताम् ततः स्फोटः अनुमातुं शक्यते किल। ध्वनिः तत्र न भवति। ध्वनिः वर्णः वर्तते किल वस्तु ध्वनिः अपि मास्तु भोः वर्णाः सन्ति किल ये तावत् ध्वनिं स्वीकुर्वन्ति तेपि वर्णानाम् अभिव्यक्तिं स्वीकुर्वन्ति। ध्वनिभिः कैयटपक्षे ध्वनिभिः अभिव्यञ्जनम् इति उच्यते। तेपि वर्णानाम् अभिव्यक्तिं स्वीकुर्वन्ति अपरमार्थानाम्। कदाचित् हस्तचेष्टादिद्वारा यदि सूचयति तदा कथं तत्र तु स्फोटस्य आवश्यकता नास्ति।
अनुमानमेव साक्षात् अनुमानं नैयायिकमतेपि पक्षद्वयम् उच्यते किल आमाम् अस्तु धन्यवादः अस्तु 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 श्वः अन्विताभिधानम् अस्ति विषयः किञ्चित् भवन्तोऽपि दृष्ट्वा आगच्छन्तु ग्रन्थं श्वः अन्विताभिधानविषये उच्यते एवं किल श्वः अन्विताभिधानम् इति मन्ये श्वः अन्विताभिधानं भवति परश्वः स एव विषयः सत्यम् अन्ये प्रश्नाः सन्ति चेत् पृच्छन्तु कृपया शीघ्रं पृच्छन्तु श्रीनिवासमूर्तिवर्य प्रश्नाः सन्ति वा अरविन्द कुमार पाण्डे प्रश्नाः सन्ति वा प्रश्नाः सन्ति चेत् पृच्छन्तु प्रणामः हा। तत्र प्राकृतध्वनिः वैकृतध्वनिः वर्तते ध्वनेः तत्र भेदद्वयं तत्र उच्चारणं कृत्वा तत्र द्वयोः कथं भेदः वक्तव्यः इति जिज्ञासा अहं न जानामि प्राकृतध्वनिः वैकृतध्वनिः इति विषये अहं न जानामि अत्र यावदहं जानामि श्लोकवार्तिकेपि प्राकृतध्वनिः वैकृतध्वनिः इति भेदः न लिखितः इति मन्ये कुत्र अस्ति वाक्यपदीये वर्तते अहं न जानामि अथवा प्राकृतध्वनिः वैकृतध्वनिः इत्यस्य भेदः वायुविशेषः किल ध्वनिः प्रकृतिभूतध्वनिः ततः परिणतः ध्वनिः वैकृतध्वनिः इति वक्तुं शक्यते तत्तु मया न दृष्टमस्ति इदमपि अहं वदामि मया श्लोकवार्तिकं दृष्टमस्ति साक्षात् मया हरिकारिकायां न दृष्टं श्लोकवार्तिके महान् विस्तरः वर्तते स्फोटवादस्य अनन्तरं शास्त्रदीपिकायां वर्तते एवम् अन्यान्यग्रन्थेषु तत्र तत्र वर्तते मुक्तावल्यामपि वर्तते शाङ्करभाष्यव्याख्यानेषु वर्तते तत्र तत्र दृष्टमस्ति मया साक्षात् हरिकारिका न दृष्टा अन्ये अन्ये पृष्ठकामाः सन्ति वा न इति मन्ये गुरुवर्य प्रश्नाः न तर्हि सन्ति तु धन्यवादाः श्वः कः विषयः इति पश्यन्नस्मि श्वः विषयः उमामहेश्वरः उक्तवान् यथा भवता चिन्तितं तथैव तदेव तत्र श्वः तावत् अन्विताभिधानम् अभिहितान्वयश्च इति वर्तते परश्वः सुबर्थविषये वर्तते अनन्तरं समासादिषु वृत्तिविचारः वर्तते अनन्तरं शाब्ददोषः अस्तु नमस्कारः धन्यवादाः नमः सर्वेभ्यः।